श्रीमन नारायणीयम दशकम मूंड भक्ति प्रार्थना श्री हरये नमः गोविंद नाम संकीर्तनम पठन्तो नामानि प्रदबर सिंधौ निगतिताः स्मरन्तो रूपं ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्ताः त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् गदक्लिष्टं कष्टं तव चरणसेवारसभरे अपि अनासक्तं चित्तं भवति बत विष्णो कुरुदयाम् भवत्पादाम्बोजस्मरणरसिको नामनिवहान् अहं गायं कुहचन विभत्स्यामि विजने कृपाते जाता चेत् किमिव न हि लभ्यं तनुभृतां मदीयक्लेशौघप्रशमनदशा नाम क्रियति न केके लोके अस्मिन् अनिशमयि शोका विरहिताः भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते मुनिप्रौढारूढाः जगति खलु गूढात्मगतयः भवत्पादाम्बोजस्मरणविरुजो नारदमुखाः चरन्तीशस्वैरं सततपरिनिर्भात्परचित् सदानन्दाद्वैतप्रसरपरिमग्नाः किमपरम् भवद्भक्तिस्पीथा भवतु मम सैव प्रशमयेत् अशेषक्लेशौघं न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिः तव च वचनं नैगमवचः भवेन्नित्यारथ्या पुरुषवचनप्रायम् अखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिलपरिथाप प्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयं मिलन् महानन्दाद्वैतं दिशति किमतः प्रार्थ्यमपरम् विदूय क्लेशान्मयि कुरु चरणयुग्मं धृतरसं भवक्षेत्रप्राप्तो करमपि च ते पूजनविधौ भवन्मूर्त्या लोके नयनम् अतथे पादतुलसी परिग्राणे ग्राणं श्रवणमपि ते चारुचरिते प्रभूत्वा यद्यापि प्रसदचरिते मामकहृदि त्वदीयं तद्रूपं परमरसचिद्रूपमुदीयात् उदञ्चन्द्रो मांचो गलितबहुहर्षो शृणिवहो यथा विस्मर्यासं दरुपशमपीडा परिभवान् मरुद्गेहाधीश त्वयि खलु परांचो अपि सुखिनः भवत्स्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूद्वरदगदभारं प्रशमयन् भवद्भक्तो थंसं झटिति कुरु मां कंसदमन किमुक्तै भूयोभिः तव हि करुणा यावदुदीयात् अहं तावद्देव प्रहितविविधार्थ प्रलपितः पुरकृप्ते पाधे वरद तव नेष्यामि दिवसान् यथाशक्तिव्यक्तं नतिनुतिनिषेवा विरचयन् श्रीहरे नमः गोपिका जीवनस्मरणं।